ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 5 श्लोक 5। तत्र असौ तत्र असौ तत्र असौ तत्रासौ तत्रासौ तत्रासौ। त्रिगुणात्मकः अपि त्रिगुणात्मकः अपि त्रिगुणात्मकः अपि त्रिगुणात्मकोऽपि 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 च महान् च महान् च महान्। सत्त्वप्रधानः स्वयं सत्त्वप्रधानः स्वयं सत्त्वप्रधानः स्वयं सत्त्वप्रधानस्वयं सत्त्वप्रधानस्वयं सत्त्वप्रधानस्वयं। तत्रासौ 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 त्रिगुणात्मकोऽपि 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 च महान् च महान् च महान्। सत्त्वप्रधानस्वयं सत्त्वप्रधानस्वयं सत्त्वप्रधानस्वयं। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं। जीवे अस्मिन् खलु जीवे अस्मिन् खलु जीवे अस्मिन् खलु। निर्विकल्पं निर्विकल्पं निर्विकल्पम् अहमिति अहमिति अहमिति। निर्विकल्पमहमिति निर्विकल्पमहमिति निर्विकल्पमहमिति। उद्बोध उद्बोध उद्बोध। निष्पादकः निष्पादकः निष्पादकः। जीवेऽस्मिन् खलु जीवेऽस्मिन् खलु जीवेऽस्मिन् खलु। निर्विकल्पमहमिति निर्विकल्पमहमिति निर्विकल्पमहमिति। उद्बोध निष्पादकः उद्बोध निष्पादकः उद्बोध निष्पादकः। जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोध निष्पादकः। जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोध निष्पादकः। जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोध निष्पादकः। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं। जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोध निष्पादकः। जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोध निष्पादकः। जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोध निष्पादकः। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं। जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोध निष्पादकः। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं। जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोध निष्पादकः। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं। जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोध निष्पादकः। चक्रे अस्मिन् चक्रे अस्मिन् चक्रे अस्मिन् चक्रेऽस्मिन् चक्रेऽस्मिन् चक्रेऽस्मिन्। सविकल्पबोधक सविकल्पबोधक सविकल्पबोधक। महत्तत्त्वं महत्तत्त्वं महत्तत्त्वं। महान् महान् महान्। खलु असौ खलु असौ खलु असौ। खल्वसौ खल्वसौ खल्वसौ। चक्रेऽस्मिन् चक्रेऽस्मिन् चक्रेऽस्मिन्। सविकल्पबोधक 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 महत्तत्त्वं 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 महन्तत्त्वं महन्तत्त्वं महन्तत्त्वं। महान् खल्वसौ महान् खल्वसौ महान् खल्वसौ। चक्रेऽस्मिन् सविकल्पबोधकमहन्तत्त्वं महान् खल्वसौ। चक्रेऽस्मिन् सविकल्पबोधकमहन्तत्त्वं महान् खल्वसौ। चक्रेऽस्मिन् सविकल्पबोधकमहन्तत्त्वं महान् खल्वसौ। सम्पुष्टं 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 त्रिगुणैः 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 तमः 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 अतिबहुलम् अतिबहुलम् अतिबहुलम्। सम्पुष्टं त्रिगुणैः तम सम्पुष्टं त्रिगुणैः तम सम्पुष्टं त्रिगुणैः तम सम्पुष्टं त्रिगुणैस्तमः सम्पुष्टं त्रिगुणैस्तमः सम्पुष्टं त्रिगुणैस्तमः। सम्पुष्टं त्रिगुणैस्तमः अतिबहुलं सम्पुष्टं त्रिगुणैस्तमः अतिबहुलं सम्पुष्टं त्रिगुणैस्तमः अतिबहुलं सम्पुष्टं त्रिगुणैस्तमोऽतिबहुलं सम्पुष्टं त्रिगुणैस्तमोऽतिबहुलं सम्पुष्टं त्रिगुणैस्तमोऽतिबहुलं। विष्णो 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 भवत्प्रेरणात् भवत्प्रेरणात् भवत्प्रेरणात्। विष्णो भवत्प्रेरणात् विष्णो भवत्प्रेरणात् विष्णो भवत्प्रेरणात्। सम्पुष्टं त्रिगुणैस्तमोऽतिबहुलं विष्णो भवत्प्रेरणात्। सम्पुष्टं त्रिगुणैस्तमोऽतिबहुलं विष्णो भवत्प्रेरणात्। सम्पुष्टं त्रिगुणैस्तमोऽतिबहुलं विष्णो भवत्प्रेरणात्। सम्पुष्टं त्रिगुणैस्तमोऽतिबहुलं विष्णो भवत्प्रेरणात्। चक्रेऽस्मिन् सविकल्पबोधकमहन्तत्त्वं महान् खल्वसौ। चक्रेऽस्मिन् सविकल्पबोधकमहन्तत्त्वं महान् खल्वसौ। चक्रेऽस्मिन् सविकल्पबोधकमहन्तत्त्वं महान् खल्वसौ। सम्पुष्टं त्रिगुणैस्तमोऽतिबहुलं विष्णो भवत्प्रेरणात्। सम्पुष्टं त्रिगुणैस्तमोऽतिबहुलं विष्णो भवत्प्रेरणात्। सम्पुष्टं त्रिगुणैस्तमोऽतिबहुलं विष्णो भवत्प्रेरणात्। चक्रेऽस्मिन् सविकल्पबोधकमहन्तत्त्वं महान् खल्वसौ। सम्पुष्टं त्रिगुणैस्तमोऽतिबहुलं विष्णो भवत्प्रेरणात्। चक्रेऽस्मिन् सविकल्पबोधकमहन्तत्त्वं महान् खल्वसौ। सम्पुष्टं त्रिगुणैस्तमोऽतिबहुलं विष्णो भवत्प्रेरणात्। चक्रेऽस्मिन् सविकल्पबोधकमहन्तत्त्वं महान् खल्वसौ। सम्पुष्टं त्रिगुणैस्तमोऽतिबहुलं विष्णो भवत्प्रेरणात्। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं। जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधननिष्पादकः। जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधनिष्पादकः। जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधनिष्पादकः। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं। जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधनिष्पादकः। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं। जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधनिष्पादकः। चक्रेऽस्मिन् सविकल्पबोधकमहन्तत्त्वं महान् खल्वसौ। चक्रेऽस्मिन् सविकल्पबोधकमहत्तत्त्वं महान् खल्वसौ। चक्रेऽस्मिन् सविकल्पबोधकमहत्तत्त्वं महान् खल्वसौ। सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात्। सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात्। सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात्। चक्रेऽस्मिन् सविकल्पबोधकमहत्तत्त्वं महान् खल्वसौ। सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात्। चक्रेऽस्मिन् सविकल्पबोधकमहत्तत्त्वं महान् खल्वसौ। सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात्। चक्रेऽस्मिन् सविकल्पबोधकमहत्तत्त्वं महान् खल्वसौ। सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात्। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधनिष्पादकः। चक्रेऽस्मिन् सविकल्पबोधकमहत्तत्त्वं महान् खल्वसौ। सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात्। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधनिष्पादकः। चक्रेऽस्मिन् सविकल्पबोधकमहत्तत्त्वं महान् खल्वसौ। सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात्। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधनिष्पादकः। चक्रेऽस्मिन् सविकल्पबोधकमहत्तत्त्वं महान् खल्वसौ। सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात्। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधनिष्पादकः। चक्रेऽस्मिन् सविकल्पबोधकमहत्तत्त्वं महान् खल्वसौ। सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात्। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधनिष्पादकः। चक्रेऽस्मिन् सविकल्पबोधकमहत्तत्त्वं महान् खल्वसौ। सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात्। तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमिति उद्बोधनिष्पादकः। चक्रेऽस्मिन् सविकल्पबोधकमहत्तत्त्वं महान् खल्वसौ। सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात्।